मंगलम् देवदेवाय राजराजाय मंगलम् मंगलम् नादनाधाय कालकालाय मंगलम् मंगलम् कार्तिकेयाय गंगापुत्राय मंगलम् मंगलम् जिष्णुजेशाय वल्लीनाथाय मंगलम् मंगलम् शंभुपुत्राय जयंतीशाय मंगलम् मंगलम् सुकुमाराय सुब्रह्मण्याय मंगलम् मंगलम् तारकजिते गणनाथाय मंगलम् मंगलम् शक्तिहस्ताय वह्निजाताय मंगलम् मंगलम् बाहुलेयाय महासेनाय मंगलम् मंगलम् स्वामिनाथाय मंगलम् सरजन्मने अष्टनेत्रपुरीसाय षण्मुखायास्तु मंगलम् कमलासनवागीस वरदायास्तु मंगलम् श्रीगौरीगर्भजाताय श्रीकण्डतनयाय च श्रीकान्तभागिनेयाय श्रीमत्स्कन्दाय मंगलम् श्रीवल्लीरमणापाद श्रीकुमाराय मंगलम् श्रीदेवसेनाकान्ताय श्रीविशाखाय मंगलम् मंगलम् पुण्यरूपाय पुण्यश्लोकाय मंगलम् मंगलम् पुण्ययशसे मंगलम् पुण्यतेजसे।